शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगीध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथम्। ओम नमो भगवते वासुदेवाय नमः। ओम विश्वं विष्णुवखट्कारो भूतभव्य भवत प्रभु भूतकृत भूतभृत भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमं गति अव्ययः पुरुषः साक्षी क्षेत्रज्ञ अक्षरेव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः सार्वभूतादिनिधि अव्ययः सम्भवो भावनो भरतः प्रभवः प्रभु ईश्वरः स्वयंभू शम्भुवादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमर प्रभु विश्वकर्मा मनुष्वष्टा सविष्टः सविरो ध्रुवः अग्राः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतः त्रिकुकुबधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रम अनुत्तमो दुराधर्कः कृतज्ञः कृतियात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अह सवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादि अच्युतः वृखा कपीयमेयात्मा सर्वयोग विनिश्रितः वसु वसु मनाः सत्या समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृखाकृति रुद्रो बहुशिरा बभ्रू विश्वयोनिः सुतिस्रवाः अमृतः शाश्वतः स्थाणुवरारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वकसेनो जनार्दनः वेदो वेदविद अव्यंग्यो वेदांगो वेदविद कवि लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रष्टः चतुर्भुजः ब्राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनुभो विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्रांशु अमोघः श्रुतिवर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महादिति अनिर्देश वपु श्रीमानमेयात्मा महादृढ महेशवासो मही भरता श्रीनिवासः सतां गति अनिरुद्ध सुरानन्दो गोविन्दो गोविन्दाम्पति मरीचः दमनो हंसः सुपर्णो भुजगो उत्तमः हिरण्यनाभ सुतपाः पद्मनाभ प्रजापति अमृत्युः सर्वदृक् सिंहासन्नधाता सन्निमाने स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुः गुरुतमो धाम सत्यः सत्यपराक्रमः निमिखो अनिमिखः स्रग्वी वाचस्पति उदारधि अग्रणीः ग्रामणी श्रीमान् न्यायो नेतः शमीरणः सहस्रमूर्धा विश्वात्मा सहस्रयक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह सवर्तको वहिनः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृक् विश्वभुक् विभु सत्कर्ता सकृतः साधु जहन्नुः नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृत शुचि सिद्धार्था सिद्धि संकल्पः सिद्धिदः सिद्धि साधनः वृखा हि वृखभो विष्णु वृख परवा वृखोदरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसु नैकरूपो बृहद्रूपः सिद्धिविष्टः प्रकाशनः ओजः तेजो दुतिधरः प्रकाशात्मा प्रतापनः रिद्धः अस्पष्टाक्षरो मन्त्रः चन्द्रांशो भास्करद्युतिः
अमृतांशुदभवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्य भवतनाथः पवनः पावनो अनिलः कामः कामकृतकान्तः कामः कामप्रद प्रभु युगादिकृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपस्य सहस्रजिते अनन्तजित इष्टो विशिष्टा शिखण्डिनो को वृखा क्रोधः क्रोधकृतकर्ता विश्वबाहु महीधर अच्युतः प्रथितः प्राणः प्राणदो वासो वनिजः अपामनिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः अस्कन्दः अस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकः तारणः तारः शूरः शौरिः जनेश्वरः अनुकूलः शतावरतः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्दिरुद्धो वृद्धात्मा महा अक्षो करुणध्वज अतुलः शर्भो भीमः समयज्ञो हविहरि सर्वलक्षणलक्षणियो लक्ष्मीवान् समित जयः वीक्षरो रोहितो मार्गो हेतुः दामोदरः सः महीधरो महाभागो वेगवान् अमिताशनः उद्भवः चोगणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः पररद्विपरमः स्पष्टः तुष्टः पुष्टः सुभेक्षणः रामो विरामो बिरजो मार्गो नेयो नयोनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्दोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थाणु प्रमाणं बीजम् अव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्वणः सविष्टो अबुधर्मयूपो महामख न शत्रुनेमि न क्षत्री क्षमः क्षामः समीहिनः यज्ञ इज्यो महेजेश्वरः क्रतुः सत्रं सतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानम उत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरो जित क्रोधो वीरबाहु विदारणः स्वापनः सावसो व्यापीरैकयात्मानैक कर्मकृत वत्सरो वत्सलो वस्ती रत्नगर्भो धनेश्वरः धर्मगुग धर्मकृत धर्मी सदसत अक्षरम् अक्षरम् अविज्ञातः सहस्रांशु विधाता कृतलक्षणः गभस्तनेमि सतत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरु उत्तरो गोपति गोप्ता ज्ञानगम्यः पुरातनः शरीरभूत भृद्भोक्ता कपिलो भूरिदक्षिणा सोमपो अमृतपः सोमः पुरुजितपुरुषोत्तमः विनियोजयः सत्यसन्धो दशा अहर्य सात्वतां पति जीवो विनयिता साक्षी मुकुन्दो अमित विक्रमः अम्भो निधिर्नमतात्मा महोदधिशयो अन्तकः अजो महा अहरे स्वाभावयोजिता मित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदनीपति त्रिपदश्रीदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुखेळः कनकयङ्गदी गुह्यो गम्भीरो गहनो गुप्तचक्र गदाधरः मेधाः स्वाङ्गो वजितः कृष्णो दृढः सङ्कर्षणो अच्युतः वरुणो वारुणो वृक्षः उत्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्यः सहिष्णुगति सप्तमः सुधन्वाखण्ड परसुदारुणो द्रविणप्रदः दिवेश्रिक सर्वदृक् व्यासो वाचकपति अयोनिजः त्रिसामा सामगः साम निर्वाणं भेषजम्भिसक संन्यासकृत क्षमः शान्तो निष्ठा शान्तिः परायणम् सुगाङ्गः शान्तिदः स्रष्टा कुमुदः कुबलेशः गोहितो गोपति गोप्ता वृषभयक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेम कृत शिवः
श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वच्छः स्वङ्गः शतानन्दो नन्दी ज्योति गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिचिह्न संशयः उदीरः सर्वतः चतुर्निशः शाश्वतः स्थिरः भूषयो भूषणो भूति विशोकः शोकनाशनः अचर्षमानर्पितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो अमित विक्रमः कालनेमि निहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश वपुः विष्णुः वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रिय महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतु महायज्वा महायज्ञो महावि अस्तवः स्तव प्रियः स्तोतः स्तुतिः स्तोतारण प्रियः पूर्णः पुरीतः पुण्यः पुण्यकीर्तिरनामयः मनोजवतीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुसुमनाहदि सद्गति सकृति सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो अनलः दर्पः दर्पदो दृप्तो दुर्धरो अथ पराजितः विश्वमूर्ति महामूर्ति दिक्तमूर्ति अमूर्तिमान् अनेकमूर्ति अव्यक्तः शतमूर्ति शताननः एकोनैकैसवः कः किं यत् तत्पदनोत्तमम् लोकबन्धो लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमांगो वरङ्गः चन्दनाङ्गदी वीरः विक्मः शून्यो घृताशीर्यचलचलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृखोदुतिधरः शर्वशस्त्रघृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्वेदो चतुर्गति चतुरात्मा चतुर्भावः चतुर्वेद विवेकपात् समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः सुभांगो लोकसारंगः सुतन्तुवस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागेश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधः कुमुदः कुन्दरः कुन्दः पर्जनेयः पावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुगतः शुद्धः शत्रुजिच्छत्रुतापनः न क्रोधो औदुम्बरो अश्वत्थः चारुरान्द्रनिषूदनः सहस्रेऽर्चिः सप्तजीवः सप्तैधा सप्तवाहनः अमूर्तिरन्घो चिन्तयो भयकृतभयनाशनः अणुबृहत् कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्रागवंशो वंशवर्धनः भारभृत् कथितो योगी योगीशः सर्वकामदः आश्रमः समरः क्षामा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रिय अहर्यो अहर्यः प्रियकृत प्रीतिवर्धनः विहाय सगति ज्योति सुरुचिभूत भुग विभु रवि विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भुग भोक्ता सुखदो नैकजो अग्रजः अनिर्वर्णः सदा मर्खी लोकदुष्टानम् अद्भुतः सनातनतमः कपिलः कपि अव्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुन्दली चक्री विक्रमूर्जित शासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः तेशलो दक्षो दक्षिणः क्षमीडाम्बरः विद्यतमो वीतभयः पुण्यश्रवणकीर्तनः
उत्तराणो दुष्कृताः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तसृजितमन्युभयापः चतुर्षो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिभूभुवो लक्ष्मीसु वीरो रुचिरेऽङ्गदः जननो जनजन्मादि भीमो भीम पराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पडः प्रमाणं प्राणनिलयः प्राणभृत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूगर्भः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिः यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृत यज्ञकृत यज्ञी यज्ञभुक यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्यम् अन्नादेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा क्षितिसः पापनाशनः शङ्खवृनन्दकी चक्री शारङ्ग धनुवा गदाधर रथांग पाणि रक्षोभ्यः सर्वप्रहरणायुधो नमः इति वनमाली गति सारंगी शंखी चक्री चानंदकी श्रीमान नारायणो विष्णुः वासुदेवो अभिरक्षतु श्रीमान नारायणो विष्णुः वासुदेवो अभिरक्षतु इति श्री विष्णु सहस्रनामम् सम्पूर्णम्।